Start. My name is Charvika. My father's name is Narayan Swami. My mother name is Lakshmi Prasanna. My sister name is Vaibhavi. I am studying grade 2. Uh, my my teacher name is Anuradha ma'am. I am going to tell 16th chapter. Okay. अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायः सपार्जवम् अहिंसा सत्यमक्रोधः त्यागश्चान्तिरपैशुनम् दयाभूतेष्वलोलुत्वं माधवं हीरचापलं तेजः क्षमारुतिश्चौर्यं मद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारतादम्भो दर्भोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदा मासुरीं दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैवासुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पाद मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्भं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूचिताः तानहं विजतः పూరం మళ్ళీ చెప్పినానా माम् కామమాశ్రిత్య దుష్పూరం काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः यजन्ते नाम मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयान् च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशुश्रुतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थं मन्यान् येनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्ये यज्ञज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजलसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धाः धनमानपदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्भं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूर्यताः तानहं भृजत क्रूरान् संसारेषु नरार्दम क्षुपाञ्जरश्रमशुभानासु ईश्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि मम प्राप्तेव कौन्तेय ततो यान्त्यद्दमां गतिं त्रिविद्धं नरकस्यैदं द्वारं नाशनात्मनः कामक्रोधस्तदा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनश्रेयः ततो याति परां गतिम् यस्याश्रविदमुच्छ्रित्य यजन्ते श्रद्धयान् वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अथ षोडश दैवासुरसम्पद्विभागयोगो नाम షోడశోధ్యాయః ఓకే నాన్న కంగారు ఎందుకు నాన్న
ఇక్కడ ద్వారం నాశనమాత్మనః నాత్మనః అంటున్నావు. క్షిపామ్యజస్రమశుభాన్ 19th శ్లోకంలో 3వ పదం నానా. ఓకేనా? ఇక్కడ కానంతే 10th శ్లోకం నుంచి 17th శ్లోకాకి జంప్ అవుతున్నావు. రోజు అలాగే జంప్ అవుతున్నావు కదా, అది గుర్తుపెట్టుకోవాలి నాన్న. ఓకేనా? మహాప్రాణాలు ఇంకా చెప్పాలి నాన్న, ఈరోజు మిస్ చేసిన ఫాస్ట్ కంగారు ఎందుకు చెప్పు. ఓకే, ఇంకా అదర్వైజ్ అంతా బాగా చెప్పినావు. ఓకేనా? నెక్స్ట్ చాప్టర్ బాగా ఇవ్వు మళ్ళీ. ఓకేనా?